भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयम्। जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह राममद्वयम्। निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयम्। सः प्रपञ्चकल्पितं यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयम्। निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयम्। भवाब्धिपूतरूपकं यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयम्। महासुवाक्यबोधकैर्विराजमानवाक्पदैः परब्रह्मव्यापकं भजेह राममद्वयम्। शिवप्रदं सुखप्रदं भवच्चिदं भ्रमापहं विराजमानदैशिकं भजेह राममद्वयम्। रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भाषितमिदं शृणुते मनुष्यः। विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहनिलये लभते च मोक्षम्। इति श्रीव्यासप्रोक्त श्रीरामाष्टकं सम्पूर्णम्।